अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थतामसे अधर्मम् धर्मम् इति या मन्यते तमसा आवृता सर्व अर्थान् विपरीतान् च बुद्धि सा पार्थ तामसी अधर मन्धर मितिया अधर मन्धर मितिया।, मितिया मन्यते तामसाप्रता मन्यते तामसाप्रता सर्वार्थान् विपरीतांश्च सर्वार्थान् विपरीतांश्च बुद्धिस्सा पार्थतामसि बुद्धिस्सा पार्थतामसि अधर्मम् धर्ममिति या मन्यते तमसा मृता अधर्मम् धर्ममिति या मन्यते तमसा सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थतामसि सर्वार्थान् विपरीतांश्च बुद्धिस्सा पार्थतामसी अधर्मं धर्ममिति या मन्यते तमसा वृता सर्वार्थान् विपरीतांश्च बुद्धिस्सा पार्थतामसी अधर्मम् धर्ममिति या मन्यते तमसा सर्वार्थान् बुद्धिः सा